श्री शनि भार्या एवं शनि स्तोत्रम्। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्वरम्। ॐ नमोऽर्कपुत्राय शनैश्वराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गीयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवति कदाचन। ध्वजनि धामनि चैव कंकाली कलहप्रिया कलहे कण्टकी चापि अजामहिषि तुरङ्गमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यवर्धते। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्वरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गीयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोड
क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनि धामनि चैव कंकाली कलहप्रिया कलहे कंटकी चापि अजामहिषि तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यवर्धते यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यम् नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतम् नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गीयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनि धामनि चैव कंकाली कलहप्रिया कलहे कंटकी चापि अजामहिषि तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यवर्धते यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यम् नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतम् नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे
मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यैभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनि धामनि चैव कंकाली कलहप्रिया कलहे कंटकी चापि अजामहिषि तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यवर्धते यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यैभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनि धामनि चैव कंकाली कलहप्रिया कलहे कंटकी चापि अजामहिषि तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति
सुख सौभाग्यवर्धते। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्वरम्। ॐ नमोऽर्कपुत्राय शनैश्वराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गीयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवति कदाचन। ध्वजनि धामनि चैव कंकाली कलहप्रिया कलहे कण्टके चापि अजामहिषि तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यवर्धते। यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्वरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गीयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन।
क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनि धामनि चैव कंकाली कलह प्रिया कलहे कंटकी चापि अजामहिषि तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यवर्धते यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनि धामनि चैव कंकाली कलह प्रिया कलहे कंटकी चापि अजामहिषि तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यवर्धते यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मा
फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यैभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनि धामनि चैव कंकाली कलहप्रिया कलहे कंटकी चापि अजामहिषि तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यवर्धते यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यैभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनि धामनि चैव कंकाली कलहप्रिया कलहे कंटकी चापि अजामहिषि तुरंगमा नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यवर्धते
यः पुरा राजभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्वरम् ॐ नमोऽर्कपुत्राय शनैश्वराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गीयकौशिकस्यापि पिप्लादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रू कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्द पिप्लादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवति कदाचन ध्वजनि धामनि चैव कंकाली कलहप्रिया कलहे कण्टकी चापि अजामहिषि तुरङ्गमा नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यवर्धते श्री शनिभार्या एवं शनिस्तोत्रम् श्री शनैश्चरार्पणमस्तु। ओम श्री शनैश्चराय नमः।